महाभारतम् समरसन्नाहः। कृष्णः द्वारकां प्रति गतवान्। अनन्तरम् उपप्लव्ये धर्मराजः, विराटः इत्यादयः राजानः युद्धस्य सिद्धताम् आरब्धवन्तः। मन्त्रिभिः, बन्धुभिः, मित्रैः च सह अनुक्षणं प्रस्थाय आगन्तव्यम् इति सर्वेभ्यः राजभ्यः विराटः, द्रुपदः च मिलित्वा वार्तां प्रेषितवन्तः। तां वार्तां ज्ञातवन्तः राजानः पाण्डवविषयकप्रीतेः कारणेन विराटद्रुपदयोः विषये आदरः आसीत् इति कारणेन वा उपप्लव्यं प्रति आगमनम् आरब्धवन्तः। पाण्डवानां पक्षे युद्धसन्नाहः वेगेन प्रचलन् अस्ति इति ज्ञातवन्तः कौरवाः अपि स्वस्य मित्रेभ्यः आह्वानं प्रेषितवन्तः। एवं भाविनः कौरव-पाण्डवयोः युद्धस्य निमित्तं सर्वत्र कार्यम् आरब्धम्। महतः सैन्यस्य चलनेन समग्रे भूमण्डले एव कम्पनम् आरब्धम्। तन्मध्ये द्रुपदः स्वस्य पुरोहितं कौरवाणां समीपं प्रेषयितुम् इच्छन् तम् उक्तवान्, श्रीमन्, भवान् विवेकी, धृतराष्ट्रः कीदृशः, धर्मराजः च कीदृशः इति भवान् सम्यक् जानाति एव। कौरवाः केन प्रकारेण पाण्डवान् वञ्चितवन्तः इति धृतराष्ट्रः अपि जानाति। विदुरेण निवारिते सत्यपि पुत्रस्य इच्छां पुरस्कुर्वन् धृतराष्ट्रः द्यूतार्थं धर्मराजम् आहूतवान्। तादृशाः कौरवाः पाण्डवेभ्यः राज्यं नादातव्यम् इति अधुना निश्चितवन्तः सन्ति। भवान् गत्वा धृतराष्ट्रं धर्मं बोधयतु। तस्मिन् कार्ये विदुरः भवतः साहाय्यं करिष्यति। यदि भवान् सभायां दुर्योधनस्य दुर्गुणान्, पाण्डवानां सद्गुणान् च वदेत्, तर्हि तेषां पक्षे विद्यमानाः केचन वा अधर्मार्थं युद्धकरणं तिरस्कुर्युः। तेषु भेदजननम् एव भवतः प्रथमं कार्यम्। दुर्योधनादिभिः भवतः किञ्चिदपि भयं मास्तु, यतः भवान् न केवलं दूतः, अपि तु ज्येष्ठः अस्ति अपि इति। ततः द्रुपदस्य पुरोहितः स्वस्य शिष्यगणेन सह हस्तिनापुरं प्रति प्रस्थितवान्। अनन्तरं पाण्डवाः अपि सर्वेषां राज्ञां समीपं दूतान् प्रेषितवन्तः। किन्तु कृष्णं द्रष्टुं स्वयम् अर्जुनः एव प्रस्थितवान्। गूढचराणां द्वारा पाण्डवानां कार्ययोजनां सर्वां ज्ञात्वा दुर्योधनः अल्पेन परिवारेण सह स्वयं द्वारकां प्रति प्रस्थितवान्। अर्जुनः दुर्योधनश्च एकस्मिन् एव दिने द्वारकां प्राप्तवन्तौ। उभौ अपि यदा कृष्णस्य गृहं प्राप्तवन्तौ तदा कृष्णः निद्रामग्नः आसीत्। कृष्णस्य शिरसः दिशि एकम् आसनम् अस्ति। प्रथमं गतः दुर्योधनः साक्षात् गत्वा तस्मिन् आसने उपविष्टवान्। अनन्तरं गतः अर्जुनः कृष्णस्य पादयोः समीपे हस्तौ बद्ध्वा स्थितवान्। किञ्चित् कालानन्तरं जागरितः कृष्णः उत्थाय प्रथमं पादयोः समीपे स्थितवन्तम् अर्जुनं दृष्टवान्। अनन्तरं शिरसः समीपे उपविष्टवन्तं दुर्योधनं दृष्टवान्। कृष्णः उभयोः अपि कुशलं विचार्य आतिथ्यम् अपि कृत्वा तयोः आगमनकारणं पृष्टवान्। तदा दुर्योधनः मन्दहासेन सह उक्तवान्, कृष्ण, भाविनि युद्धे भवता अस्माकं साहाय्यं करणीयम्। भवतः दृष्ट्या अहम् अर्जुनः च समानौ, यतः अस्माकं बन्धुता समाना एव। अहं भवन्तं द्रष्टुं प्रथमम् आगतः अस्मि, अतः मम साहाय्यकरणम् एव न्याय्यम् इति। तदा कृष्णः, भोः दुर्योधन, भवान् प्रथमः स्यात् नाम, परन्तु अहं प्रथमम् अर्जुनं दृष्टवान् अस्मि, अतः अहम् उभयोः अपि साहाय्यं करिष्यामि। कनिष्ठाय अर्जुनाय प्रष्टुं प्रथमः अवकाशः दीयते मया।
मम समीपे मादृशाः 10,000 योद्धारः सन्ति। मम स्वीकरणस्य अङ्गीकारः उचितः उत सैन्यस्य स्वीकरणस्य अङ्गीकारः इति निर्णयतु अर्जुनः। अहं तु युद्धं न करिष्यामि, मार्गदर्शनमात्रं करिष्यामि। अर्जुन, भवान् अनयोः कतरत् इच्छति इति पृष्टवान्। अर्जुनः कृष्णस्य उपस्थितिम् एव अङ्गीकृतवान्। 10,000 गोपयोद्धान् दुर्योधनः सन्तोषेण अङ्गीकृतवान्। ततः सः बलरामस्य समीपं गत्वा युद्धे साहाय्यं करोतु इति प्रार्थितवान्। तदा बलरामः, भोः दुर्योधन, यदा अहम् अभिमन्योः विवाहार्थं विराटनगरीं गतवान् आसम्, तदा एव उभयोः अपि विषये समभावं प्रकटितवान् आसम्। किन्तु तत् कृष्णस्य सम्मतं न आसीत्। तदा एव अहं निर्णीतवान् यत् अहं कस्यापि साहाय्यं न करिष्यामि इति। अपि च भवादृशाय महावीराय अन्यस्य साहाय्यम् आवश्यकं किम्? गच्छतु, क्षत्रियधर्मानुगुणं युद्धं करोतु इति उक्तवान्। दुर्योधनः महदानन्देन बलरामम् आलिङ्ग्य जयः लब्धः एव इति भावितवान्। ततः सः कृतवर्मणः समीपं गत्वा तम् अपि साहाय्यं प्रार्थितवान्। कृतवर्मा दुर्योधनाय एकाक्षोहिणीसेनां दत्तवान्। एवं दुर्योधनः स्वस्य आगमनस्य कार्यं साधयित्वा महता सन्तोषेण हस्तिनापुरं प्रति गतवान्। दुर्योधनस्य गमनस्य अनन्तरं कृष्णः अर्जुनम् उद्दिश्य, भोः अर्जुन, अहं युद्धं न करोमि इति उक्तवान् अस्मि, तथापि भवान् किमर्थं महतीं सेनां परित्यज्य माम् एव चितवान् इति पृष्टवान्। तदा अर्जुनः, तां समग्रां सेनां भवान् एकः एव जेतुं शक्नोति, तथैव सर्वान् शत्रून् अहम् एकः एव जेतुं शक्नोमि। यदि भवान् युद्धं कुर्यात् तर्हि जयस्य कीर्तिः सर्वा भवदीया एव भविष्यति। मदर्थं किमपि न अवशिष्यते। ममापि कीर्तेः आकाङ्क्षा अस्ति। अतः एव अहं भवन्तं चितवान् अस्मि। किन्तु भवता मम किञ्चित् साहाय्यं करणीयम्। भवान् यदि मम सारथिः भवेत् तर्हि अहं न केवलं कौरवसेनाम् अपि तु त्रीन् लोकान् अपि जेतुं शक्नुयाम। अतः कृपया भवान् मम एताम् एकाम् इच्छां पूरयतु इति प्रार्थितवान्। निश्चयेन भवतः इच्छां पूरयिष्यामि इति कृष्णः अर्जुनाय वचनं दत्त्वा तं ततः प्रेषितवान्। मद्रदेशस्य महाराजः नकुलसहदेवयोः मातुलः शल्यः पाण्डवैः प्रेषितस्य दूतस्य द्वारा निमन्त्रणं प्राप्तवान्। सः पाण्डवानां साहाय्यं कर्तुम् एकाक्षोहिणीमितं सेनां स्वीकृत्य महारथिभिः स्वपुत्रैः सह प्रस्थितवान्। सेनया सह तत्र तत्र वासं कुर्वन् सः पाण्डवानां स्थानं प्रति आगच्छन् आसीत्। शल्यः पाण्डवानां साहाय्यं कर्तुम् आगच्छन् अस्ति इति वार्तां चाराणां द्वारा ज्ञात्वा दुर्योधनः यत्र यत्र शल्यः वासं कृतवान् तत्र सर्वत्र उत्तमाः वासव्यवस्थाः कारितवान् स्वस्य जनानां द्वारा। तेषाम् आगमनात् पूर्वमेव तात्कालिकवसतिगृहाणि निर्माय तानि अलङ्कृत्य तेषां स्वागतस्य व्यवस्थां करोति स्म सः। समीचीनां भोजनव्यवस्थां च कारयित्वा मनोरञ्जनार्थम् अपि व्यवस्थां कारयति स्म। अतः शल्यस्य प्रयाणम् अत्यन्तं सुखकरम् आसीत्। एताः सर्वाः व्यवस्थाः धर्मराजेन कारिताः इति मत्वा कदाचित् शल्यः, यः एतादृशीं सुव्यवस्थां कृतवान् अस्ति, तम् अत्र आनयन्तु। सः यत् पृच्छति तद् अहं दास्यामि इति उक्तवान्। तदा रहस्यरूपेण तेन सह एव स्थितः दुर्योधनः अग्रे आगतवान्। शल्यः योग्यरीत्या तस्य सत्कारं कृत्वा, भवान् यद् इच्छति तत् पृच्छतु, निश्चयेन ददामि इति उक्तवान्।
अनुक्षणं दुर्योधनः हे राजन् भवान् मम सैन्यस्य अधिपतिः भवतु इति उक्तवान्। तदा शल्यः तस्य इच्छाम् अङ्गीकृत्य दुर्योधन भवान् अधुना स्वनगरं प्रति गच्छतु। मया धर्मराजेन सह किञ्चित् वार्तालापः करणीयः अस्ति। तेन सह सम्भाषणं कृत्वा अहं भवतः समीपम् आगमिष्यामि इति उक्तवान्। धर्मराजेन मिलित्वा शीघ्रमेव प्रत्यागच्छतु। अस्माकं जयः भवदधीनः अस्ति इति उक्त्वा दुर्योधनः शल्यम् आलिङ्ग्य हस्तिनापुरं प्रति प्रस्थितवान्। अनन्तरं शल्यः उपप्लव्ये विद्यमानं पाण्डवानां शिबिरं गत्वा तत्र धर्मराजस्य आतिथ्यं प्राप्य नकुलसहदेवौ प्रीत्या आलिङ्ग्य स्वसमीपे उपवेश्य धर्मराजेन सह सम्भाषणं कुर्वन् भोः धर्मराज कुशलं खलु? भगवतः अनुग्रहेण भवान् सकुशलम् अरण्यवासम् अज्ञातवासं च समापितवान् अस्ति। राज्यात् निर्वासितैः कष्टेन विना किं वा अन्यत् अनुभूयते? अतः अधुना कौरवान् युद्धे जित्वा सुखं प्राप्नोतु। एतावत् कष्टम् अनुभूतं चेदपि भवान् अनुजैः सह सन्तोषेण एव अस्ति इति एतत् दृष्ट्वा अहं सन्तुष्टः अस्मि। ततोपि अधिकं किमपि न अपेक्षे अहम् इति उक्तवान्। अनन्तरं मार्गे दुर्योधनेन कृतस्य अतिथिसत्कारस्य वार्तां निवेद्य अनन्यगत्या कथं तस्मै वचनं दातव्यम् अभवत् इति धर्मराजं निवेदितवान् शल्यः। सर्वं श्रुत्वा धर्मराजः शल्यम् उक्तवान्, भोः राजन्, भवान् योग्यं कार्यमेव कृतवान् अस्ति। आत्मनः तोषकाणां प्रतितोषणं ज्येष्ठानां कर्तव्यम् एव। तेन सह भवता अस्माकं साहाय्यम् अपि किञ्चित् करणीयम्। भवान् युद्धे कृष्णस्य समानः अस्ति। यदा कर्णार्जुनयोः युद्धं भविष्यति तदा भवता एव कर्णस्य सारथ्यं करणीयं भविष्यति इत्यत्र सन्देहः एव नास्ति। यतः अर्जुनस्य सारथेः कृष्णस्य समबलः कौरवाणां सेनायाम् अन्यः नास्ति। तथा कर्णस्य सारथ्यसमये अर्जुनस्य रक्षणं भवतः दायित्वम्। कर्णस्य उत्साहभङ्गः यथा स्यात् तथा भवता करणीयम्। एषा एव मम प्रार्थना इति। तस्य उत्तररूपेण शल्यः उक्तवान्, भोः धर्मज, अवकाशे लब्धे निश्चयेन दुराचारिणः कर्णस्य उत्साहभङ्गं करिष्यामि एव। अर्जुनः यथा जयं प्राप्नुयात् तथा करणं मम दायित्वम् इति। अनन्तरं धर्मराजेन वनवासे अज्ञातवासे च अनुभूतं कष्टं सर्वं श्रुत्वा शल्यः देवेन्द्रः केन प्रकारेण कष्टानि अनुभूतानि इति विषये कथाम् उक्तवान्। त्वष्टृप्रजापतिः इन्द्रं जेतुम् इच्छन् विश्वरूपनामकं पुत्रं सृष्टवान्। विश्वरूपस्य त्रीणि शिरांसि आसन्। तादृशः त्रिशिरस्कः विश्वरूपः इन्द्रपदवीं प्राप्तुं तपः आरब्धवान्। सः तपसि यशस्वी भवेत् इति भीतः इन्द्रः तस्य तपोभङ्गं कर्तुम् अप्सरसः प्रेषितवान्। किन्तु ताः विश्वरूपस्य मनः विचालयितुं न शक्ताः। तदा इन्द्रः स्वयं गत्वा विश्वरूपं वज्रायुधेन प्रहृत्य मारितवान्। तेन तात्कालिकरूपेण इन्द्रस्य भयं दूरं गतम्। किन्तु शीघ्रमेव ततोपि महती आपत् आपतिता। इन्द्रः स्वपुत्रं विश्वरूपं मारितवान् इति ज्ञात्वा कुपितः त्वष्टा इन्द्रस्य मारणार्थं वृत्रं सृष्टवान्। पितुः आज्ञां पालयन् प्रलयकालस्य रुद्रः इव व्यवहरन् वृत्रः स्वर्गं गत्वा युद्धार्थम् इन्द्रम् आहूतवान्। इन्द्रस्य शस्त्राशास्त्राणां प्रहारम् अपरिगणयन् वृत्रः इन्द्रं गृहीत्वा निगीर्णवान् एव। अनन्तरं वृत्रः अजानन् यदा जृम्भणं कृतवान् तदा इन्द्रः तस्य मुखतः बहिः आगत्य
तेन सह युद्धं कर्तुम् अशक्नुवन् युद्धं परित्यज्य पलायनं कृतवान्। पश्चात् इन्द्रः अन्याभिः देवताभिः सह विष्णोः समीपं गत्वा स्वकष्टानि निवेद्य वृत्रस्य हननार्थम् उपायं सूचयतु इति प्रार्थितवान्। वृत्रः इदानीम् एव मरणं न प्राप्नोति, अतः अधुना तस्य मैत्रीसम्पादनम् एव वरम् इति विष्णुः इन्द्रं सूचितवान्। तदा इन्द्रः ऋषिभिः सह वृत्रस्य समीपं गतवान्। ऋषयः वृत्रम् उक्तवन्तः, भवान् इन्द्रं जेतुं न शक्नोति, इन्द्रः अपि भवन्तं जेतुं न शक्नोति, अतः उभौ अपि सन्धानं कृत्वा सन्तोषेण जीवताम् इति। तेषां वचनम् अङ्गीकुर्वन् वृत्रः सन्धिं कृत्वा इन्द्रेण सह प्रीत्या आदरेण च व्यवहारं कृतवान्। किन्तु इन्द्रः वृत्रस्य मारणाय समयं प्रतीक्षमाणः कदाचित् समुद्रतीरे विहरन्तम् एकाकिनं वृत्रं वज्रायुधेन प्रहृत्य मारितवान्। वृत्रविश्वरूपयोः मारणात् प्राप्तेन पापेन इन्द्रः मतिभ्रान्तः सन् यत्र कुत्रापि अटनम् आरब्धवान्। इन्द्रः कुत्र गतः इति देवताः न ज्ञातवत्यः। अतः इन्द्रस्य स्थाने तैः अन्यः नियोजनीयः अभवत्। सर्वे ऋषयः मिलित्वा नहुषस्य समीपं गत्वा इन्द्रपदवीग्रहणं कृत्वा भवान् त्रीन् लोकान् अपि पालयतु इति प्रार्थितवन्तः। अनुवर्तते।